सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः तथा वाच्यः सर्वः स्वमतिपरिणामावधिगृह्णन् ममाप्येष स्तोत्रे हरनिरपवादः परिकरः सकस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्फीता वाचः परममृतं निर्मितवतः स्तव ब्रह्मन् किं वा कपिसुरगुरोर्विस्मयपदम् मम तवैश्वर्यं यत्तत् जगदुदय रक्षा प्रलयकृत् त्रैवस्तो व्यस्तं त्रिशिषु गुणभिन्नासु तनुषु अभाव्यानामस्मिन् वरद रमणीयामरमणीं विहन्तुं व्याक्रोशिं विदधतैहैके जडधियः सरदुस्थो हतधियः कुतर्कोऽयं कांश्चिन् मुखरयति मोहाय जगतः अजन्मानो लोकः किमवयववन्तोऽपि जगतां मधिष्ठातारं किं भवविधिरनादृत्य भवति अनीशो वा कुर्या भुवन योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्याद्रुजुकुटिलनाना पथजुषां नृणामेको गम्यस्त्वमसि पयसामर्णव इव सुरास्तां तां वृद्धिं दधति च भवद्भ्रूप्रणिहितां न हि त्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्त्वध्रुवमिदं परो द्रव्याद्रव्ये जगति गदति व्यस्तविषये समस्तेऽपि तस्मिन् पुरमथनतैर्विस्मतैव स्तुवन् जिह्रेमि त्वां न खलु ननु दृष्टा मुखरिता
यदुपरि विरिञ्चो हरिरथः परिच्छेतुं याता वनलमनलस्कन्दवपुषः ततो भक्ति श्रद्धा भरगुरुगृणद्भ्यां गिरिशयत् स्वयं तस्ते ताभ्यां तव किमनुवृत्तेन फलति शिरः पद्मश्रेणी रचितचरणाम्भोरुहबले स्थिरायास्त्वद्भक्ते स्त्रिपुरहरवे स्फूर्जितमिदम् अमोष्य त्वत्सेवा समधिगतसारं भुजवनं बलात् कैलासेति त्वदधिवसतौ विक्रमयतः खलः यदृद्धिं सूत्राम्नो वरद परमोच्चैरपि सति अधश्चक्रे बाणः परिजनविधेयस्त्रिभुवनः न तच्चित्रं तस्मिन् वरिवसितरि त्वच्चरणयो न कस्याप्युन्नत्यै भवति शिरसत्वय्यवनति अकाण्ड ब्रह्माण्ड क्षयचकितदेवासुरकृपा विधेयस्यासीद्यस्त्रिनयनविषं संहृतवतः सकल्माशकण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असिद्ध्यार्थानेव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखः सपश्यन्निशत्वा मितरसुरसाधारणमभूत् स्मर स्मर्तव्यात्मा न हि वसिषुपथ्यः परिभवः महीपादाघातात् व्रजति सहसा संशयपदम् पदं विष्णोर्भ्राम्यत् भुजपरिघरोग्नग्रगहणं मुहूर्द्योर्दोस्थं या यनिभृतजटा ताडितटता जगद्रक्षायै त्वं नटसि ननु वामैव विभूता शिरसि ते जगद्वीपाकारं जलधिवलयं तेन कृतमित्यनेनैवोनेयं धृतमहिमदिव्यं तव वपुः रथः शोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रताङ्गे चन्द्रार्कौ रथचरणपाणिः शरयति दिधाक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधेय क्रीड्यन्तो न खलु परतन्त्रः प्रबुधियः हरिस्ते साहस्रं
कमलबलिमाधाय पदयो यदेकोनेतस्मिन् निजमुदहर नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगताम् त्वां सम्प्रेक्ष्य क्रतुषु फलदान प्रतिभुवं श्रुतौ श्रद्धां बद्ध्वा दृढपरिकरः कर्मसुजनं क्रियादक्षो दक्षः क्रतुपतिरधीशस्तनुभृतां नशीणामार्तिज्यं शरणदसदस्यः सुरगणः प्रजानाथं नाथ प्रसभमभिकं स्वां दुहितरं गतं रोहितभूतां धीरमयिषु मृष्यस्य वपुषा धनुष्पाणेयार्तं दिवमपि सपत्राकृतममुं त्रसन्तं तेऽद्यापि त्यजति न मृगव्याधरभसः यदि स्त्रैणं देवी यमनिरतदेहार्धघटना दवैति त्वामत्या बत वरदमुग्धा युवतयः श्मशानेष्वा क्रीडा स्मरहरपिशाचा सहचरा चिताभस्मालेपः स्रगपि निकरोति परिकरः अमङ्गल्यं शीलं तव भवतु नामैव अखिलं तथापि स्मर्तॄणां वरद परमं मङ्गलमसि मनः प्रत्यग्चित्ते सविधमवधायात्तमरुतः प्रहृष्यद्रोमाणः प्रमदसलिलोत्सङ्गितदृशः यदालोक्यालादं हृदैव निमज्यामृतमये तदत्यन्तस्तत्त्वं किमपि यमिनस्तत् किल भवान् परिच्छिन्नामेवं त्वयि परिणता बिभ्रतु गिरं न विद्मस्तत्त्वं वयमिह तु यत्त्वं न भवसि त्रयीं तिस्रो वित्रिस्त्रिभुवनमथो त्रीणपि सुरा नकाराद्यैर्वर्णैस्त्रिभिरभिदधतीर्ण विकृति
द्रौपदीरथोग्रहसह महांस्तथा भीमेशानां विधियदभिधानाष्टकमिदम् अमुष्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मे धाम्ने प्रविहितनमस्योऽस्मि भवते नमो निर्दिष्ठाय प्रियदवदविष्ठाय च नमो नमः क्षोदिष्ठाय स्मरहरमहेष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमो नमः सर्वस्मै ते तदिदमिति शर्वाय च नमः बहुलरजसे विश्ववोपत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्त्वोद्रिक्तो मृडाय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः कृशपरिणति चेतः क्लेशवश्यं क्वचेदं क्व च तव गुणसीमोल्लङ्घिनी शश्वतृद्धिः इति चकितं मन्दीकृत्य मा भक्तिराधा वरदचरणोस्ते वाक्यपुष्पोपहारम् असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखा लेखनी पत्रमूर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं न याति असुरसुरमुनीन्द्रैरर्चिते अस्येन्दुमौले ग्रथिगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगणवरिष्ठः पुष्पदन्ताभिधानो रुचिरमघुरवृत्तेः स्तोत्रमेतच्चकार अहर्हरनवध्यं धुर्जटे स्तोत्रमेतत् पठति परं भक्त्या शुद्धचित्तपुमान्यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिमांश्च महेशान्नापरो देवो महिम्नो नापरा स्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरोः परं दीक्षादानं तपस्तीर्थं ज्ञानं यागादिका क्रिया महिम्नः तव पाठस्य कलां नार्हन्ति षोडशी कुसुमदशननामा सर्वगन्धर्वराजः शिशुशशिधरमौलेर्देवदेवस्य दासः स खलु निजमहिम्नो भ्रष्टेवास्य रोषा स्तवनमिदं कार्षीद्दिव्यदिव्यं महिम्नः सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुं पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेताः व्रजति शिवसमीपं किन्नरैः स्तूयमानः स्तवनमिदं मोघं पुष्पदन्तप्रणीतम् आस्माप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनौपम्यं मनोहारि शिवमीश्वर वर्णनम् इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेशः प्रीयतां मे सदा शिवः तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः एककालं
द्विकालं वा त्रिकालं यः पठे नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते। श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेशः।